सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूज्यः वृक्षः। केभ्यश्चित् वर्षेभ्यः प्राक् सुमात्राद्वीपे एकस्मिन् पर्वते आसीत् कश्चन तपस्वी। सः करुणामयः वृद्धश्च। तस्य मुखे दीर्घं श्वेतं श्मश्रु आसीत्। वृक्षस्य वल्कलमेव वस्त्रत्वेन धरति स्म सः। वने प्राप्तानि फलानि खादन् जीवति स्म सः। सर्वदा गुहायामेव आधिक्येन उपविशन् तपः आचरन् बाह्यप्रपञ्चविषये अनासक्तः आसीत् सः तपस्वी। तदा तदा कृषिकाः ग्रामात् आगत्य स्वकष्टानि निवेद्य तस्य मार्गदर्शनं प्राप्नुवन्ति स्म। सः तपस्वी अपि कृषिकाणां साहाय्यकरणे कदाचिदपि अनासक्तिं न दर्शयति स्म। तस्मिन्नेव पर्वते अन्ये अपि केचन तपस्विनः आसन्। यथा वृद्धतपस्वी करोति तथा ते कठिनां साधनां कर्तुं न शक्नुवन्ति स्म। अतः तस्य विषये महती असूया आसीत् तेषाम्। यदा वृद्धतपस्वी बहिरागच्छेत् तदा ते तपस्विनः रहसि स्थित्वा दूषितं फलं शिलाखण्डं वा तदुपरि क्षिपन्तः तं पीडयन्ति स्म। किन्तु वृद्धतपस्वी तु कदाचिदपि असन्तोषम् अप्रकटयन् शान्ततया तिष्ठति स्म। एकदा वृद्धतपस्वी बुभुक्षया पीडितः सन् फलानि अन्विष्यन् अरण्ये गच्छन् आसीत्। तदवसरे सर्वे असूयापराः तपस्विनः एकीभूय एकस्याः बृहत्याः शिलायाः उपरि पदानि स्थापयन्तं तं वृद्धतपस्विनम् अधः पातयितुं प्रयासं कृतवन्तः। तदा सः वृद्धतपस्वी हे भगवन् मां पाहि इति करुणया प्रार्थितवान्। यावत् तस्य वचनानि न समाप्तानि तावता कश्चन महान् सर्पः आकाशात् अपतत् तपस्विनः पादस्य समीपे। एतत् दृष्ट्वा ते असूयापराः सर्वे भयचकिताः सन्तः स्वप्रयत्नात् विरताः अभवन्। तावता सर्पः पुच्छस्य आधारेण तिष्ठन् फणां प्रासारयत्। फणायाः अधः तिष्ठन् वृद्धतपस्वी अपायरहितः अभवत्। अपरक्षणे प्रसारितफणातः शाखाः उद्भूताः। तत्र कश्चन वृक्षः दृष्टिगोचरतां गतः। तपस्विनः सर्वे अपि पश्चात्तापम् अनुभवन्तः तस्य वृद्धतपस्विनः पादौ गृहीत्वा महामहिमन् वयं क्षन्तव्याः। अस्माभिः भवतः महातपोबलम् इदानीं ज्ञातम्। इतः परं कदाचिदपि अस्मासु कश्चित् अन्यः वा यदि भवन्तं पीडयेत् तर्हि अस्य वृक्षस्य शाखाः खड्गः भूत्वा तं मारयेत् इति अकथयन्। ततः आरभ्य तज्जातीयस्य वृक्षस्य शाखा एव परशोः दण्डत्वेन उपयुज्यमाना अभवत् लोके। तज्जातीयस्य वृक्षस्य काष्ठेन सज्जीकृतेन दण्डेन युक्तः
परशुः सर्वत्रापि जयं प्राप्नोति इति जनश्रुतिः अस्ति। तज्जातीयः वृक्षः श्रद्धया पूज्यते अद्यापि।